श्रीगणाध्यक्षस्तोत्रम् भरद्वाज उवाच। कथं स्तुतो गणाध्यक्षस्तेन राजा महात्मना, यथा तेन तपस्तप्तं तन्मे वद महामते। सूत उवाच। चतुर्थे दिवसे राजा स्नात्वा त्रिसवणं द्विज, रक्ताम्बरधरो भुक्त्वा रक्तगन्धानुलेपनः, सुरक्तकुसुमैर्हृद्यैर्विनायकमथार्चयत्, रक्तचन्दनतोयेन स्नानपूर्वं यथाविधि, विलिप्य रक्तगन्धेन रक्तपुष्पैः प्रपूजयत्। ततोऽसौ दत्तवान् धूपमाज्ययुक्तं सचन्दनं, नैवेद्यं चैव हारिद्रं गुडखण्डघृतप्लुतम्। एवं सुविधिना पूज्य विनायकमथास्तवेत्। इक्ष्वाकुरुवाच। नमस्कृत्य महादेवं स्तोष्येऽहं तं विनायकं, महागणपतिं सूरमजितं ज्ञानवर्धनम्, एकदन्तं द्विदन्तं च चतुर्दन्तं चतुर्भुजं, त्र्यक्षं त्रिशूलहस्तं च रक्तनेत्रं वरप्रदम्, आम्बिकेयं शूर्पकर्णं प्रचण्डं च विनायकम्, आरक्तं दण्डिनं चैव वह्निवक्त्रं हुतप्रियम्, अनर्चितो विघ्नकरः सर्वकार्येषु योनिरिणां, तं नमामि गणाध्यक्षं भीममुग्रामुमासुतं, मदमत्तं विरूपाक्षं भक्तिविघ्ननिवारकं, सूर्यकोटिप्रतीकासं भिन्नाञ्जनसमप्रभं, बुद्धं सुनिर्मलं शान्तं नमस्यामि विनायकं। नमोऽस्तु गजवक्त्राय गणानां पतये नमः, मेरुमन्दररूपाय नमः कैलासवासिने, विरूपाय नमस्तेऽस्तु नमस्ते ब्रह्मचारिणे, भक्तस्तुताय देवाय नमस्तुभ्यं विनायक। त्वया पुराणपूर्वेषां देवानां कार्यसिद्धये गजरूपं समास्थाय त्रासिताः सर्वदानवाः, ऋषीणां देवतानां च नायकत्वं प्रकाशितं, यतस्ततः सुरैरग्रे पूज्यसे त्वं भवात्मज। त्वमाराध्य गणाध्यक्षं सर्वज्ञं कामरूपिणं, कार्यार्थं रक्तकुसुमै रक्तचन्दनवारिभिः, रक्ताम्बरधरो भूत्वा चतुर्थ्यामर्चयज्जपेत्, त्रिकालमेककालं वा पूजयेन्नियतासनः, राजानं राजपुत्रं वा राजमन्त्रिणमेव वा, राज्यं च सर्वविघ्नेश वशं कुर्यात् सराष्ट्रकम्, अविघ्नं तपसो मह्यं कुरु नौमि विनायक। मयेत्थं संस्तुतो भक्त्या पूजितश्च विशेषतः, यत्फलं सर्वतीर्थेषु सर्वयज्ञेषु यत्फलं, तत्फलं पूर्णमाप्नोति स्तुत्वा देवं विनायकं। विषमं न भवेत्तस्य न च गच्छेत् पराभवं, न च विघ्नो भवेत्तस्य जातो जातिस्मरो भवेत्। य इदं पठते स्तोत्रं षड्भिर्मासैर्वरं लभेत्, संवत्सरेण सिद्धिं च लभते नात्र संशयः। सूत उवाच। एवं स्तुत्वा पुरा राजा गणाध्यक्षं द्विजोत्तम, तापसं वेशमास्थाय तपश्चर्तुं गतो वनम्, उत्सृज्य वस्त्रं नागत्वक् सदृशं बहुमूल्यकं, कठिनां तु त्वचं वाक्षीं कट्यां धत्ते नृपोत्तमः, तथा रत्नानि दिव्यानि वलयानि निरस्यतु, अक्षसूत्रमलङ्कारं फलैः पद्मस्य शोभनं,
तथोत्तमाङ्गे मुकुटं रत्नहाटकशोभितं त्यक्त्वा जटाकलापं तु तपोर्थे बिभ्रियान्नृपः। भरद्वाज उवाच कथं स्तुतो गणाध्यक्षस्तेन राजा महात्मना यथा तेन तपस्तप्तं तन्मे वद महामते। सूत उवाच चतुर्थे दिवसे राजा स्नात्वा त्रिसवणं द्विज रक्ताम्बरधरो भुक्त्वा रक्तगन्धानुलेपनः सुरक्तकुसुमैर्हृद्यैर्विनायकमथार्चयत् रक्तचन्दनतोयेन स्नानपूर्वं यथाविधि विलिप्य रक्तगन्धेन रक्तपुष्पैः प्रपूजयत्। ततोऽसौ दत्तवान् धूपमाज्ययुक्तं सचन्दनं नैवेद्यं चैव हारिद्रं गुडखण्डघृतप्लुतम् एवं सुविधिना पूज्य विनायकमथास्तवेत्। इक्ष्वाकुरुवाच नमस्कृत्य महादेवं स्तोषेऽहं तं विनायकं महागणपतिं सूरमजितं ज्ञानवर्धनम् एकदन्तं द्विदन्तं च चतुर्दन्तं चतुर्भुजं त्र्यक्षं त्रिशूलहस्तं च रक्तनेत्रं वरप्रदम् आम्बिकेयं शूर्पकर्णं प्रचण्डं च विनायकम् आरक्तं दण्डिनं चैव वह्निवक्त्रं हुतप्रियम् अनर्चितो विघ्नकरः सर्वकार्येषु यो नृणां तं नमामि गणाध्यक्षं भीममुग्रामुमासुतं मदमत्तं विरूपाक्षं भक्तिविघ्ननिवारकं सूर्यकोटिप्रतीकाशं भिन्नाञ्जनसमप्रभं बुद्धं सुनिर्मलं शान्तं नमस्यामि विनायकं। नमोऽस्तु गजवक्त्राय गणानां पतये नमः मेरुमन्दररूपाय नमः कैलासवासिने विरूपाय नमस्तेऽस्तु नमस्ते ब्रह्मचारिणे भक्तस्तुताय देवाय नमस्तुभ्यं विनायक। त्वया पुराणपूर्वेषां देवानां कार्यसिद्धये गजरूपं समास्थाय त्रासिताः सर्वदानवाः ऋषीणां देवतानां च नायकत्वं प्रकाशितं यतस्ततः सुरैरग्रे पूज्यसे त्वं भवात्मज। त्वमाराध्य गणाध्यक्षं सर्वज्ञं कामरूपिणं कार्यार्थं रक्तकुसुमै रक्तचन्दनवारिभिः रक्ताम्बरधरो भूत्वा चतुर्थ्यामर्चयज्जपेत् त्रिकालमेककालं वा पूजयेन्नियतासनः राजानं राजपुत्रं वा राजमन्त्रिणमेव वा राज्यं च सर्वविघ्नेश वशं कुर्यात् सराष्ट्रकम् अविघ्नं तपसो मह्यं कुरु नौमि विनायक। मयेत्थं संस्तुतो भक्त्या पूजितश्च विशेषतः यत्फलं सर्वतीर्थेषु सर्वयज्ञेषु यत्फलं तत्फलं पूर्णमाप्नोति स्तुत्वा देवं विनायकं। विषमं न भवेत् तस्य न च गच्छेत् पराभवं न च विघ्नो भवेत् तस्य जातो जातिस्मरो भवेत्। य इदं पठते स्तोत्रं षड्भिर्मासैर्वरं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। सूत उवाच एवं स्तुत्वा पुरा राजा गणाध्यक्षं द्विजोत्तम तापसं वेशमास्थाय तपश्चर्तुं गतो वनम् उत्सृज्य वस्त्रं नागत्वक् सदृशं बहुमूल्यकं कठिनां तु त्वचं वाक्षीं कट्यां धत्ते नृपोत्तमः तथा रत्नानि दिव्यानि
वलयानि निरस्यतु अक्षसूत्रमलङ्कारं फलैः पद्मस्य शोभनं तथोत्तमाङ्गे मुकुटं रत्नहाटकशोभितं त्यक्त्वा जटाकलापं तु तपोर्थे बिभ्रियान्नृपः। भरद्वाज उवाच कथं स्तुतो गणाध्यक्षस्तेन राजा महात्मना यथा तेन तपस्तप्तं तन्मे वद महामते। सूत उवाच चतुर्थे दिवसे राजा स्नात्वा त्रिसवणं द्विज रक्ताम्बरधरो भुक्त्वा रक्तगन्धानुलेपनः सुरक्तकुसुमैर्हृद्यैर्विनायकमथार्चयत् रक्तचन्दनतोयेन स्नानपूर्वं यथाविधि विलिप्य रक्तगन्धेन रक्तपुष्पैः प्रपूजयत्। ततोऽसौ दत्तवान् धूपमाज्ययुक्तं सचन्दनं नैवेद्यं चैव हारिद्रं गुडखण्डघृतप्लुतम् एवं सुविधिना पूज्य विनायकमथास्तवेत्। इक्ष्वाकुरुवाच नमस्कृत्य महादेवं स्तोषेऽहं तं विनायकं महागणपतिं सूरमजितं ज्ञानवर्धनम् एकदन्तं द्विदन्तं च चतुर्दन्तं चतुर्भुजं त्र्यक्षं त्रिशूलहस्तं च रक्तनेत्रं वरप्रदम् आम्बिकेयं शूर्पकर्णं प्रचण्डं च विनायकम् आरक्तं दण्डिनं चैव वह्निवक्त्रं हुतप्रियम् अनर्चितो विघ्नकरः सर्वकार्येषु यो नृणां तं नमामि गणाध्यक्षं भीममुग्रामुमासुतं मदमत्तं विरूपाक्षं भक्तिविघ्ननिवारकं सूर्यकोटिप्रतीकाशं भिन्नाञ्जनसमप्रभं बुद्धं सुनिर्मलं शान्तं नमस्यामि विनायकं। नमोऽस्तु गजवक्त्राय गणानां पतये नमः मेरुमन्दररूपाय नमः कैलासवासिने विरूपाय नमस्तेऽस्तु नमस्ते ब्रह्मचारिणे भक्तस्तुताय देवाय नमस्तुभ्यं विनायक। त्वया पुराणपूर्वेषां देवानां कार्यसिद्धये गजरूपं समास्थाय त्रासिताः सर्वदानवाः ऋषीणां देवतानां च नायकत्वं प्रकाशितं यतस्ततः सुरैरग्रे पूज्यसे त्वं भवात्मज। त्वमाराध्य गणाध्यक्षं शर्वज्ञं कामरूपिणं कार्यार्थं रक्तकुसुमै रक्तचन्दनवारिभिः रक्ताम्बरधरो भूत्वा चतुर्थ्यामर्चयज्जपेत् त्रिकालमेककालं वा पूजयेन्नियतासनः राजानं राजपुत्रं वा राजमन्त्रिणमेव वा राज्यं च सर्वविघ्नेश वशं कुर्यात् सराष्ट्रकम् अविघ्नं तपसो मह्यं कुरु नौमि विनायक। मयेत्थं संस्तुतो भक्त्या पूजितश्च विशेषतः यत्फलं सर्वतीर्थेषु सर्वयज्ञेषु यत्फलं तत्फलं पूर्णमाप्नोति स्तुत्वा देवं विनायकं। विषमं न भवेत् तस्य न च गच्छेत् पराभवं न च विघ्नो भवेत् तस्य जातो जातिस्मरो भवेत्। य इदं पठते स्तोत्रं षड्भिर्मासैर्वरं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। सूत उवाच एवं स्तुत्वा पुरा राजा गणाध्यक्षं द्विजोत्तम तापसं वेशमास्थाय तपश्चर्तुं गतो वनम् उत्सृज्य वस्त्रं नागत्वक् सदृशं बहुमूल्यकं
कठिनां तु त्वचं वाक्षीं कट्यां धत्ते नृपोत्तमः तथा रत्नानि दिव्यानि वलयानि निरस्यतु अक्षसूत्रमलङ्कारं फलैः पद्मस्य शोभनं तथोत्तमाङ्गे मुकुटं रत्नहाटकशोभितं त्यक्त्वा जटाकलापं तु तपोर्थे बिभ्रियान्नृपः। भरद्वाज उवाच कथं स्तुतो गणाध्यक्षस्तेन राजा महात्मना यथा तेन तपस्तप्तं तन्मे वद महामते। सूत उवाच चतुर्थे दिवसे राजा स्नात्वा त्रिसवणं द्विज रक्ताम्बरधरो भुक्त्वा रक्तगन्धानुलेपनः सुरक्तकुसुमैर्हृद्यैर्विनायकमथार्चयत् रक्तचन्दनतोयेन स्नानपूर्वं यथाविधि विलिप्य रक्तगन्धेन रक्तपुष्पैः प्रपूजयत्। ततोऽसौ दत्तवान् धूपमाज्ययुक्तं सचन्दनं नैवेद्यं चैव हारिद्रं गुडखण्डघृतप्लुतम् एवं सुविधिना पूज्य विनायकमथास्तवेत्। इक्ष्वाकुरुवाच नमस्कृत्य महादेवं स्तोषेऽहं तं विनायकं महागणपतिं सूरमजितं ज्ञानवर्धनम् एकदन्तं द्विदन्तं च चतुर्दन्तं चतुर्भुजं त्र्यक्षं त्रिशूलहस्तं च रक्तनेत्रं वरप्रदम् आम्बिकेयं शूर्पकर्णं प्रचण्डं च विनायकम् आरक्तं दण्डिनं चैव वह्निवक्त्रं हुतप्रियम् अनर्चितो विघ्नकरः सर्वकार्येषु योनिरिणां तं नमामि गणाध्यक्षं भीममुग्रामुमासुतं मदमत्तं विरूपाक्षं भक्तिविघ्ननिवारकं सूर्यकोटिप्रतीकाशं भिन्नाञ्जनसमप्रभं बुद्धं सुनिर्मलं शान्तं नमस्यामि विनायकं। नमोऽस्तु गजवक्त्राय गणानां पतये नमः मेरुमन्दररूपाय नमः कैलासवासिने विरूपाय नमस्तेऽस्तु नमस्ते ब्रह्मचारिणे भक्तस्तुताय देवाय नमस्तुभ्यं विनायक। त्वया पुराणपूर्वेषां देवानां कार्यसिद्धये गजरूपं समास्थाय त्रासिताः सर्वदानवाः ऋषीणां देवतानां च नायकत्वं प्रकाशितं यतस्ततः सुरैरग्रे पूज्यसे त्वं भवात्मज। त्वमाराध्य गणाध्यक्षं शर्वज्ञं कामरूपिणं कार्यार्थं रक्तकुसुमै रक्तचन्दनवारिभिः रक्ताम्बरधरो भूत्वा चतुर्थ्यामर्चयज्जपेत् त्रिकालमेककालं वा पूजयेन्नियतासनः राजानं राजपुत्रं वा राजमन्त्रिणमेव वा राज्यं च सर्वविघ्नेश वशं कुर्यात् सराष्ट्रकम् अविघ्नं तपसो मह्यं कुरु नौमि विनायक। मयेत्थं संस्तुतो भक्त्या पूजितश्च विशेषतः यत्फलं सर्वतीर्थेषु सर्वयज्ञेषु यत्फलं तत्फलं पूर्णमाप्नोति स्तुत्वा देवं विनायकं। विषमं न भवेत्तस्य न च गच्छेत् पराभवं न च विघ्नो भवेत्तस्य जातो जातिस्मरो भवेत्। य इदं पठते स्तोत्रं षड्भिर्मासैर्वरं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। सूत उवाच एवं स्तुत्वा पुरा राजा गणाध्यक्षं द्विजोत्तम तापसं वेशमास्थाय
तपश्चर्तुं गतो वनम् उत्सृज्य वस्त्रं नागत्वक् सदृशं बहुमूल्यकं कठिनां तु त्वचं वाक्षीं कट्यां धत्ते नृपोत्तमः तथा रत्नानि दिव्यानि वलयानि निरस्यतु अक्षसूत्रमलङ्कारं फलैः पद्मस्य शोभनं तथोत्तमाङ्गे मुकुटं रत्नहाटकशोभितं त्यक्त्वा जटाकलापं तु तपोर्थे बिभ्रियान्नृपः भरद्वाज उवाच कथं स्तुतो गणाध्यक्षस्तेन राजा महात्मना यथा तेन तपस्तप्तं तन्मे वद महामते सूत उवाच चतुर्थे दिवसे राजा स्नात्वा त्रिसवणं द्विज रक्ताम्बरधरो भुक्त्वा रक्तगन्धानुलेपनः सुरक्तकुसुमैर्हृद्यैर्विनायकमथार्चयत् रक्तचन्दनतोयेन स्नानपूर्वं यथाविधि विलिप्य रक्तगन्धेन रक्तपुष्पैः प्रपूजयत् ततोऽसौ दत्तवान् धूपमाज्ययुक्तं सचन्दनं नैवेद्यं चैव हारिद्रं गुडखण्डघृतप्लुतम् एवं सुविधिना पूज्य विनायकमथास्तवेत् इक्ष्वाकुरुवाच नमस्कृत्य महादेवं स्तोषेऽहं तं विनायकं महागणपतिं सूरमजितं ज्ञानवर्धनम् एकदन्तं द्विदन्तं च चतुर्दन्तं चतुर्भुजं त्र्यक्षं त्रिशूलहस्तं च रक्तनेत्रं वरप्रदम् आम्बिकेयं शूर्पकर्णं प्रचण्डं च विनायकम् आरक्तं दण्डिनं चैव वह्निवक्त्रं हुतप्रियम् अनर्चितो विघ्नकरः सर्वकार्येषु यो नृणां तं नमामि गणाध्यक्षं भीममुग्रामुमासुतं मदमत्तं विरूपाक्षं भक्तिविघ्ननिवारकं सूर्यकोटिप्रतीकाशं भिन्नाञ्जनसमप्रभं बुद्धं सुनिर्मलं शान्तं नमस्यामि विनायकं नमोऽस्तु गजवक्त्राय गणानां पतये नमः मेरुमन्दररूपाय नमः कैलासवासिने विरूपाय नमस्तेस्तु नमस्ते ब्रह्मचारिणे भक्तस्तुताय देवाय नमस्तुभ्यं विनायक त्वया पुराणपूर्वेषां देवानां कार्यसिद्धये गजरूपं समास्थाय त्रासिताः सर्वदानवाः ऋषीणां देवतानां च नायकत्वं प्रकाशितं यतस्ततः सुरैरग्रे पूज्यसे त्वं भवात्मज त्वमाराध्य गणाध्यक्षं सर्वज्ञं कामरूपिणं कार्यार्थं रक्तकुसुमै रक्तचन्दनवारिभिः रक्ताम्बरधरो भूत्वा चतुर्थ्यामर्चयज्जपेत् त्रिकालमेककालं वा पूजयेन्नियतासनः राजानं राजपुत्रं वा राजमन्त्रिणमेव वा राज्यं च सर्वविघ्नेश वशं कुर्यात् सराष्ट्रकम् अविघ्नं तपसो मह्यं कुरु नौमि विनायक मयेत्थं संस्तुतो भक्त्या पूजितश्च विशेषतः यत्फलं सर्वतीर्थेषु सर्वयज्ञेषु यत्फलं तत्फलं पूर्णमाप्नोति स्तुत्वा देवं विनायकं विषमं न भवेत् तस्य न च गच्छेत् पराभवं न च विघ्नो भवेत् तस्य जातो जातिस्मरो भवेत् य इदं पठते स्तोत्रं षड्भिर्मासैर्वरं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः सूत उवाच
एवं स्तुत्वा पुरा राजा गणाध्यक्षं द्विजोत्तम तापसं वेशमास्थाय तपश्चर्तुं गतो वनम् उत्सृज्य वस्त्रं नागत्वक् सदृशं बहुमूल्यकं कठिनां तु त्वचं वाक्षीं कट्यां धत्ते नृपोत्तमः तथा रत्नानि दिव्यानि वलयानि निरस्यतु अक्षसूत्रमलङ्कारं फलैः पद्मस्य शोभनं तथोत्तमाङ्गे मुकुटं रत्नहाटकशोभितं त्यक्त्वा जटाकलापं तु तपोर्थे बिभ्रियान् नृपः। भरद्वाज उवाच कथं स्तुतो गणाध्यक्षस्तेन राजा महात्मना यथा तेन तपस्तप्तं तन्मे वद महामते। सूत उवाच चतुर्थे दिवसे राजा स्नात्वा त्रिसवणं द्विज रक्ताम्बरधरो भुक्त्वा रक्तगन्धानुलेपनः सुरक्तकुसुमैर्हृद्यैर्विनायकमथार्चयत् रक्तचन्दनतोयेन स्नानपूर्वं यथाविधि विलिप्य रक्तगन्धेन रक्तपुष्पैः प्रपूजयत्। ततोऽसौ दत्तवान् धूपमाज्ययुक्तं सचन्दनं नैवेद्यं चैव हारिद्रं गुडखण्डघृतप्लुतम् एवं सुविधिना पूज्य विनायकमथास्तवेत्। इक्ष्वाकुरुवाच नमस्कृत्य महादेवं स्तोषेऽहं तं विनायकं महागणपतिं सूरमजितं ज्ञानवर्धनम् एकदन्तं द्विदन्तं च चतुर्दन्तं चतुर्भुजं त्र्यक्षं त्रिशूलहस्तं च रक्तनेत्रं वरप्रदम् आम्बिकेयं शूर्पकर्णं प्रचण्डं च विनायकम् आरक्तं दण्डिनं चैव वह्निवक्त्रं हुतप्रियम् अनर्चितो विघ्नकरः सर्वकार्येषु यो नृणां तं नमामि गणाध्यक्षं भीममुग्रामुमासुतं मदमत्तं विरूपाक्षं भक्तिविघ्ननिवारकं सूर्यकोटिप्रतीकाशं भिन्नाञ्जनसमप्रभं बुद्धं सुनिर्मलं शान्तं नमस्यामि विनायकं। नमोऽस्तु गजवक्त्राय गणानां पतये नमः मेरुमन्दररूपाय नमः कैलासवासिने विरूपाय नमस्तेऽस्तु नमस्ते ब्रह्मचारिणे भक्तस्तुताय देवाय नमस्तुभ्यं विनायक। त्वया पुराणपूर्वेषां देवानां कार्यसिद्धये गजरूपं समास्थाय त्रासिताः सर्वदानवाः ऋषीणां देवतानां च नायकत्वं प्रकाशितं यतस्ततः सुरैरग्रे पूज्यसे त्वं भवात्मज। त्वमाराध्य गणाध्यक्षं शर्वज्ञं कामरूपिणं कार्यार्थं रक्तकुसुमै रक्तचन्दनवारिभिः रक्ताम्बरधरो भूत्वा चतुर्थ्यामर्चयज्जपेत् त्रिकालमेककालं वा पूजयेन्नियतासनः राजानं राजपुत्रं वा राजमन्त्रिणमेव वा राज्यं च सर्वविघ्नेश वशं कुर्यात् सराष्ट्रकम् अविघ्नं तपसो मह्यं कुरु नौमि विनायक। मयेत्थं संस्तुतो भक्त्या पूजितश्च विशेषतः यत्फलं सर्वतीर्थेषु सर्वयज्ञेषु यत्फलं तत्फलं पूर्णमाप्नोति स्तुत्वा देवं विनायकं। विषमं न भवेत्तस्य न च गच्छेत् पराभवं न च विघ्नो भवेत्तस्य जातो जातिस्मरो भवेत्। य इदं पठते स्तोत्रं
षड्भिर्मासैर्वरं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। सूत उवाच एवं स्तुत्वा पुरा राजा गणाध्यक्षं द्विजोत्तम तापसं वेशमास्थाय तपश्चर्तुं गतो वनम्। उत्सृज्य वस्त्रं नागत्वक् सदृशं बहुमूल्यकं कठिनां तु त्वचं वाक्षीं कट्यां धत्ते नृपोत्तमः। तथा रत्नानि दिव्यानि वलयानि निरस्यतु अक्षसूत्रमलङ्कारं फलैः पद्मस्य शोभनं तथोत्तमाङ्गे मुकुटं रत्नहाटकशोभितं त्यक्त्वा जटाकलापं तु तपोर्थे बिभ्रियान् नृपः। भरद्वाज उवाच कथं स्तुतो गणाध्यक्षस्तेन राजा महात्मना यथा तेन तपस्तप्तं तन्मे वद महामते। सूत उवाच चतुर्थे दिवसे राजा स्नात्वा त्रिसवणं द्विज रक्ताम्बरधरो भुक्त्वा रक्तगन्धानुलेपनः सुरक्तकुसुमैर्हृद्यैर्विनायकमथार्चयत् रक्तचन्दनतोयेन स्नानपूर्वं यथाविधि विलिप्य रक्तगन्धेन रक्तपुष्पैः प्रपूजयत्। ततोऽसौ दत्तवान् धूपमाज्ययुक्तं सचन्दनं नैवेद्यं चैव हारिद्रं गुडखण्डघृतप्लुतम्। एवं सुविधिना पूज्य विनायकमथास्तवेत्। इक्ष्वाकुरुवाच नमस्कृत्य महादेवं स्तोषेऽहं तं विनायकं महागणपतिं सूरमजितं ज्ञानवर्धनम् एकदन्तं द्विदन्तं च चतुर्दन्तं चतुर्भुजं त्र्यक्षं त्रिशूलहस्तं च रक्तनेत्रं वरप्रदम् आम्बिकेयं शूर्पकर्णं प्रचण्डं च विनायकम् आरक्तं दण्डिनं चैव वह्निवक्त्रं हुतप्रियम् अनर्चितो विघ्नकरः सर्वकार्येषु यो नृणां तं नमामि गणाध्यक्षं भीममुग्रामुमासुतं मदमत्तं विरूपाक्षं भक्तिविघ्ननिवारकं सूर्यकोटिप्रतीकाशं भिन्नाञ्जनसमप्रभं बुद्धं सुनिर्मलं शान्तं नमस्यामि विनायकं। नमोऽस्तु गजवक्त्राय गणानां पतये नमः मेरुमन्दररूपाय नमः कैलासवासिने विरूपाय नमस्तेऽस्तु नमस्ते ब्रह्मचारिणे भक्तस्तुताय देवाय नमस्तुभ्यं विनायक। त्वया पुराणपूर्वेषां देवानां कार्यसिद्धये गजरूपं समास्थाय त्रासिताः सर्वदानवाः ऋषीणां देवतानां च नायकत्वं प्रकाशितं यतस्ततः सुरैरग्रे पूज्यसे त्वं भवात्मज। त्वमाराध्य गणाध्यक्षं शर्वज्ञं कामरूपिणं कार्यार्थं रक्तकुसुमै रक्तचन्दनवारिभिः रक्ताम्बरधरो भूत्वा चतुर्थ्यामर्चयज्जपेत् त्रिकालमेककालं वा पूजयेन्नियतासनः राजानं राजपुत्रं वा राजमन्त्रिणमेव वा राज्यं च सर्वविघ्नेश वशं कुर्यात् स राष्ट्रकम् अविघ्नं तपसो मह्यं कुरु नौमि विनायक। मयेत्थं संस्तुतो भक्त्या पूजितश्च विशेषतः यत्फलं सर्वतीर्थेषु सर्वयज्ञेषु यत्फलं तत्फलं पूर्णमाप्नोति स्तुत्वा देवं विनायकं। विषमं न भवेत् तस्य न च गच्छेत् पराभवं
न च विघ्नो भवेत् तस्य जातो जातिस्मरो भवेत्। य इदं पठते स्तोत्रं षड्भिर्मासैर्वरं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। सूत उवाच एवं स्तुत्वा पुरा राजा गणाध्यक्षं द्विजोत्तम तापसं वेशमास्थाय तपश्चर्तुं गतो वनम्। उत्सृज्य वस्त्रं नागत्वक् सदृशं बहुमूल्यकं कठिनां तु त्वचं वाक्षीं कट्यां धत्ते नृपोत्तमः। तथा रत्नानि दिव्यानि वलयानि निरस्यतु अक्षसूत्रमलङ्कारं फलैः पद्मस्य शोभनं। तथोत्तमाङ्गे मुकुटं रत्नहाटकशोभितं त्यक्त्वा जटाकलापं तु तपोर्थे बिभ्रियान्नृपः। भरद्वाज उवाच कथं स्तुतो गणाध्यक्षस्तेन राजा महात्मना यथा तेन तपस्तप्तं तन्मे वद महामते। सूत उवाच चतुर्थे दिवसे राजा स्नात्वा त्रिसवणं द्विज रक्ताम्बरधरो भुक्त्वा रक्तगन्धानुलेपनः सुरक्तकुसुमैर्हृद्यैर्विनायकमथार्चयत् रक्तचन्दनतोयेन स्नानपूर्वं यथाविधि विलिप्य रक्तगन्धेन रक्तपुष्पैः प्रपूजयत्। ततोऽसौ दत्तवान् धूपमाज्ययुक्तं सचन्दनं नैवेद्यं चैव हारिद्रं गुडखण्डघृतप्लुतम्। एवं सुविधिना पूज्य विनायकमथास्तवेत्। इक्ष्वाकुरुवाच नमस्कृत्य महादेवं स्तोषेऽहं तं विनायकं महागणपतिं सूरमजितं ज्ञानवर्धनम्। एकदन्तं द्विदन्तं च चतुर्दन्तं चतुर्भुजं त्र्यक्षं त्रिशूलहस्तं च रक्तनेत्रं वरप्रदम्। आम्बिकेयं शूर्पकर्णं प्रचण्डं च विनायकम् आरक्तं दण्डिनं चैव वह्निवक्त्रं हुतप्रियम्। अनर्चितो विघ्नकरः सर्वकार्येषु यो नृणां तं नमामि गणाध्यक्षं भीममुग्रामुमासुतं। मदमत्तं विरूपाक्षं भक्तिविघ्ननिवारकं सूर्यकोटिप्रतीकाशं भिन्नाञ्जनसमप्रभं। बुद्धं सुनिर्मलं शान्तं नमस्यामि विनायकं। नमोऽस्तु गजवक्त्राय गणानां पतये नमः। मेरुमन्दररूपाय नमः कैलासवासिने विरूपाय नमस्तेऽस्तु नमस्ते ब्रह्मचारिणे। भक्तस्तुताय देवाय नमस्तुभ्यं विनायक। त्वया पुराणपूर्वेषां देवानां कार्यसिद्धये गजरूपं समास्थाय त्रासिताः सर्वदानवाः। ऋषीणां देवतानां च नायकत्वं प्रकाशितं। यतस्ततः सुरैरग्रे पूज्यसे त्वं भवात्मज। त्वमाराध्य गणाध्यक्षं सर्वज्ञं कामरूपिणं कार्यार्थं रक्तकुसुमै रक्तचन्दनवारिभिः रक्ताम्बरधरो भूत्वा चतुर्थ्यामर्चयज्जपेत्। त्रिकालमेककालं वा पूजयेन्नियतासनः। राजानं राजपुत्रं वा राजमन्त्रिणमेव वा। राज्यं च सर्वविघ्नेश वशं कुर्यात् स राष्ट्रकम्। अविघ्नं तपसो मह्यं कुरु नौमि विनायक। मयेत्थं संस्तुतो भक्त्या पूजितश्च विशेषतः। यत्फलं सर्वतीर्थेषु सर्वयज्ञेषु यत्फलं तत्फलं पूर्णमाप्नोति
स्तुत्वा देवं विनायकं विषमं न भवेत् तस्य न च गच्छेत् पराभवं न च विघ्नो भवेत् तस्य जातो जातिस्मरो भवेत्। य इदं पठते स्तोत्रं षड्भिर्मासैर्वरं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। सूत उवाच एवं स्तुत्वा पुरा राजा गणाध्यक्षं द्विजोत्तम तापसं वेशमास्थाय तपश्चर्तुं गतो वनम्। उत्सृज्य वस्त्रं नागत्वक् सदृशं बहुमूल्यकं कठिनां तु त्वचं वाक्षीं कट्यां धत्ते नृपोत्तमः। तथा रत्नानि दिव्यानि वलयानि निरस्यतु अक्षसूत्रमलङ्कारं फलैः पद्मस्य शोभनं तथोत्तमाङ्गे मुकुटं रत्नहाटकशोभितं त्यक्त्वा जटाकलापं तु तपोर्थे बिभ्रियान् नृपः। भरद्वाज उवाच कथं स्तुतो गणाध्यक्षस्तेन राजा महात्मना यथा तेन तपस्तप्तं तन्मे वद महामते। सूत उवाच चतुर्थे दिवसे राजा स्नात्वा त्रिसवणं द्विज रक्ताम्बरधरो भुक्त्वा रक्तगन्धानुलेपनः सुरक्तकुसुमैर्हृद्यैर्विनायकमथार्चयत् रक्तचन्दनतोयेन स्नानपूर्वं यथाविधि विलिप्य रक्तगन्धेन रक्तपुष्पैः प्रपूजयत्। ततोऽसौ दत्तवान् धूपमाज्ययुक्तं सचन्दनं नैवेद्यं चैव हारिद्रं गुडखण्डघृतप्लुतम्। एवं सुविधिना पूज्य विनायकमथास्तवेत्। इक्ष्वाकुरुवाच नमस्कृत्य महादेवं स्तोषेऽहं तं विनायकं महागणपतिं शूरमजितं ज्ञानवर्धनम् एकदन्तं द्विदन्तं च चतुर्दन्तं चतुर्भुजं त्र्यक्षं त्रिशूलहस्तं च रक्तनेत्रं वरप्रदम् आम्बिकेयं शूर्पकर्णं प्रचण्डं च विनायकम् आरक्तं दण्डिनं चैव वह्निवक्त्रं हुतप्रियम् अनर्चितो विघ्नकरः सर्वकार्येषु यो नृणां तं नमामि गणाध्यक्षं भीममुग्रामुमासुतं मदमत्तं विरूपाक्षं भक्तिविघ्ननिवारकं सूर्यकोटिप्रतीकाशं भिन्नाञ्जनसमप्रभं बुद्धं सुनिर्मलं शान्तं नमस्यामि विनायकं। नमोऽस्तु गजवक्त्राय गणानां पतये नमः मेरुमन्दररूपाय नमः कैलासवासिने विरूपाय नमस्तेऽस्तु नमस्ते ब्रह्मचारिणे भक्तस्तुताय देवाय नमस्तुभ्यं विनायक। त्वया पुराणपूर्वेषां देवानां कार्यसिद्धये गजरूपं समास्थाय त्रासिताः सर्वदानवाः ऋषीणां देवतानां च नायकत्वं प्रकाशितं यतस्ततः सुरैरग्रे पूज्यसे त्वं भवात्मज। त्वमाराध्य गणाध्यक्षं शर्वज्ञं कामरूपिणं कार्यार्थं रक्तकुसुमै रक्तचन्दनवारिभिः रक्ताम्बरधरो भूत्वा चतुर्थ्यामर्चयज्जपेत् त्रिकालमेककालं वा पूजयेन्नियतासनः राजानं राजपुत्रं वा राजमन्त्रिणमेव वा राज्यं च सर्वविघ्नेश वशं कुर्यात् स राष्ट्रकम् अविघ्नं तपसो मह्यं कुरु नौमि विनायक। मयेत्थं संस्तुतो भक्त्या पूजितश्च विशेषतः
यत्फलं सर्वतीर्थेषु सर्वयज्ञेषु यत्फलं तत्फलं पूर्णमाप्नोति स्तुत्वा देवं विनायकं विषमं न भवेत् तस्य न च गच्छेत् पराभवं न च विघ्नो भवेत् तस्य जातो जातिस्मरो भवेत्। य इदं पठते स्तोत्रं षड्भिर्मासैर्वरं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। सूत उवाच एवं स्तुत्वा पुरा राजा गणाध्यक्षं द्विजोत्तम तापसं वेशमास्थाय तपश्चर्तुं गतो वनम्। उत्सृज्य वस्त्रं नागत्वक् सदृशं बहुमूल्यकं कठिनां तु त्वचं वाक्षीं कट्यां धत्ते नृपोत्तमः। तथा रत्नानि दिव्यानि वलयानि निरस्यतु अक्षसूत्रमलङ्कारं फलैः पद्मस्य शोभनं तथोत्तमाङ्गे मुकुटं रत्नहाटकशोभितं त्यक्त्वा जटाकलापं तु तपोर्थे बिभ्रियान्नृपः। भरद्वाज उवाच कथं स्तुतो गणाध्यक्षस्तेन राजा महात्मना यथा तेन तपस्तप्तं तन्मे वद महामते। सूत उवाच चतुर्थे दिवसे राजा स्नात्वा त्रिसवणं द्विज रक्ताम्बरधरो भुक्त्वा रक्तगन्धानुलेपनः सुरक्तकुसुमैर्हृद्यैर्विनायकमथार्चयत् रक्तचन्दनतो येन स्नानपूर्वं यथाविधि विलिप्य रक्तगन्धेन रक्तपुष्पैः प्रपूजयत्। ततोऽसौ दत्तवान् धूपमाज्ययुक्तं सचन्दनं नैवेद्यं चैव हारिद्रं गुडखण्डघृतप्लुतम्। एवं सुविधिना पूज्य विनायकमथास्तवेत्। इक्ष्वाकुरुवाच नमस्कृत्य महादेवं स्तोषेऽहं तं विनायकं महागणपतिं सूरमजितं ज्ञानवर्धनम् एकदन्तं द्विदन्तं च चतुर्दन्तं चतुर्भुजं त्र्यक्षं त्रिशूलहस्तं च रक्तनेत्रं वरप्रदम् आम्बिकेयं शूर्पकर्णं प्रचण्डं च विनायकम् आरक्तं दण्डिनं चैव वह्निवक्त्रं हुतप्रियम् अनर्चितो विघ्नकरः सर्वकार्येषु योनिरिणां तं नमामि गणाध्यक्षं भीममुग्रामुमासुतं मदमत्तं विरूपाक्षं भक्तिविघ्ननिवारकं सूर्यकोटिप्रतीकाशं भिन्नाञ्जनसमप्रभं बुद्धं सुनिर्मलं शान्तं नमस्यामि विनायकं। नमोऽस्तु गजवक्त्राय गणानां पतये नमः मेरुमन्दररूपाय नमः कैलासवासिने विरूपाय नमस्तेऽस्तु नमस्ते ब्रह्मचारिणे भक्तस्तुताय देवाय नमस्तुभ्यं विनायक। त्वया पुराणपूर्वेषां देवानां कार्यसिद्धये गजरूपं समास्थाय त्रासिताः सर्वदानवाः ऋषीणां देवतानां च नायकत्वं प्रकाशितं यतस्ततः सुरैरग्रे पूज्यसे त्वं भवात्मज। त्वमाराध्य गणाध्यक्षं शर्वज्ञं कामरूपिणं कार्यार्थं रक्तकुसुमै रक्तचन्दनवारिभिः रक्ताम्बरधरो भूत्वा चतुर्थ्यामर्चयज्जपेत् त्रिकालमेककालं वा पूजयेन्नियतासनः राजानं राजपुत्रं वा राजमन्त्रिणमेव वा राज्यं च सर्वविघ्नेश वशं कुर्यात् स राष्ट्रकम् अविघ्नं तपसो मह्यं
कुरु नौमि विनायक मयेत्थं संस्तुतो भक्त्या पूजितश्च विशेषतः यत्फलं सर्वतीर्थेषु सर्वयज्ञेषु यत्फलं तत्फलं पूर्णमाप्नोति स्तुत्वा देवं विनायकं विषमं न भवेत् तस्य न च गच्छेत् पराभवं न च विघ्नो भवेत् तस्य जातो जातिस्मरो भवेत्। य इदं पठते स्तोत्रं षड्भिर्मासैर्वरं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। सूत उवाच एवं स्तुत्वा पुरा राजा गणाध्यक्षं द्विजोत्तम तापसं वेशमास्थाय तपश्चर्तुं गतो वनम् उत्सृज्य वस्त्रं नागत्वक् सदृशं बहुमूल्यकं कठिनां तु त्वचं वाक्षीं कट्यां धत्ते नृपोत्तमः तथा रत्नानि दिव्यानि वलयानि निरस्यतु अक्षसूत्रमलङ्कारं फलैः पद्मस्य शोभनं तथोत्तमाङ्गे मुकुटं रत्नहाटकशोभितं त्यक्त्वा जटाकलापं तु तपोर्थे बिभ्रियान्नृपः। भरद्वाज उवाच कथं स्तुतो गणाध्यक्षस्तेन राजा महात्मना यथा तेन तपस्तप्तं तन्मे वद महामते। सूत उवाच चतुर्थे दिवसे राजा स्नात्वा त्रिसवणं द्विज रक्ताम्बरधरो भुक्त्वा रक्तगन्धानुलेपनः सुरक्तकुसुमैर्हृद्यैर्विनायकमथार्चयत् रक्तचन्दनतोयेन स्नानपूर्वं यथाविधि विलिप्य रक्तगन्धेन रक्तपुष्पैः प्रपूजयत्। ततोऽसौ दत्तवान् धूपमाज्ययुक्तं सचन्दनं नैवेद्यं चैव हारिद्रं गुडखण्डघृतप्लुतम् एवं सुविधिना पूज्य विनायकमथास्तवेत्। इक्ष्वाकुरुवाच नमस्कृत्य महादेवं स्तोषेऽहं तं विनायकं महागणपतिं सूरमजितं ज्ञानवर्धनम् एकदन्तं द्विदन्तं च चतुर्दन्तं चतुर्भुजं त्र्यक्षं त्रिशूलहस्तं च रक्तनेत्रं वरप्रदम् आम्बिकेयं शूर्पकर्णं प्रचण्डं च विनायकम् आरक्तं दण्डिनं चैव वह्निवक्त्रं हुतप्रियम् अनर्चितो विघ्नकरः सर्वकार्येषु यो नृणां तं नमामि गणाध्यक्षं भीममुग्रामुमासुतं मदमत्तं विरूपाक्षं भक्तिविघ्ननिवारकं सूर्यकोटिप्रतीकाशं भिन्नाञ्जनसमप्रभं बुद्धं सुनिर्मलं शान्तं नमस्यामि विनायकं। नमोऽस्तु गजवक्त्राय गणानां पतये नमः मेरुमन्दररूपाय नमः कैलासवासिने विरूपाय नमस्तेऽस्तु नमस्ते ब्रह्मचारिणे भक्तस्तुताय देवाय नमस्तुभ्यं विनायक। त्वया पुराणपूर्वेषां देवानां कार्यसिद्धये गजरूपं समास्थाय त्रासिताः सर्वदानवाः ऋषीणां देवतानां च नायकत्वं प्रकाशितं यतस्ततः सुरैरग्रे पूज्यसे त्वं भवात्मज। त्वमाराध्य गणाध्यक्षं सर्वज्ञं कामरूपिणं कार्यार्थं रक्तकुसुमै रक्तचन्दनवारिभिः रक्ताम्बरधरो भूत्वा चतुर्थ्यामर्चयज्जपेत् त्रिकालमेककालं वा पूजयेन्नियतासनः राजानं राजपुत्रं वा राजमन्त्रिणमेव वा।
राज्यं च सर्वविघ्नेश वशं कुर्यात् स राष्ट्रकम् अविघ्नं तपसो मह्यं कुरु नौमि विनायक मयेत्थं संस्तुतो भक्त्या पूजितश्च विशेषतः यत्फलं सर्वतीर्थेषु सर्वयज्ञेषु यत्फलं तत्फलं पूर्णमाप्नोति स्तुत्वा देवं विनायकं विषमं न भवेत् तस्य न च गच्छेत् पराभवं न च विघ्नो भवेत् तस्य जातो जातिस्मरो भवेत् य इदं पठते स्तोत्रं षड्भिर्मासैर्वरं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः सूत उवाच एवं स्तुत्वा पुरा राजा गणाध्यक्षं द्विजोत्तम तापसं वेशमास्थाय तपश्चर्तुं गतो वनम् उत्सृज्य वस्त्रं नागत्वक् सदृशं बहुमूल्यकं कठिनां तु त्वचं वाक्षीं कट्यां धत्ते नृपोत्तमः तथा रत्नानि दिव्यानि वलयानि निरस्यतु अक्षसूत्रमलङ्कारं फलैः पद्मस्य शोभनं तथोत्तमाङ्गे मुकुटं रत्नहाटकशोभितं त्यक्त्वा जटाकलापं तु तपोर्थे बिभ्रियान्नृपः इति श्रीगणाध्यक्षस्तोत्रम संपूर्णम। बुधवार के दिन 11 पाठ श्रवण करने से सभी कार्य सिद्ध होते हैं। चैनल को ज़्यादा से ज़्यादा सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। जय श्री राम।